अथ श्रीगणपति अथर्वशीर्षम् ॐ गण् गणपतये नमः ॐ भद्रं कर्णेभिणुमाय देवाः भद्रं पश्येमाक्षभीर्यजत्राः स्थिरैरङ्गे स्तु स्वा सस्तुनुभि स्तु नुभि नषेमदेवहितं यदायु स्वस्तेन इन्द्रो रुद्रश्रवाः स्वस्ति न पूषाः विश्ववेदाः स्वस्ति न शास्त्रसुहरिष्टनेमि स्वस्ति न बृहस्पदीर्धदातु ॐ शान्ति शा प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि केवलं केवलं धर्तासि हर्तासि त्वमेव सर्व खल्विदं ब्रह्मासि त्वं साक्षात्मतासि नित्यं कृतं वच्मि सत्यं वच्मि अवत्वं मा अववक्तारम् अवसोतारम् अवधातारम् अवा अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवा अपुरस्तात् अवा अवोत्तरात्तात् अवदक्षिणात्तात् अवचोधात्तात् अवधरात्ता सर्वतो मा पाहि पाहि समन्तात् कः वाण्मयच सत्त्वचिन्मयः त्वम् आनन्दमयस्य सत्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि

ब्रह्मा त्वं विष्णुस्तं रुद्धस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यास्तं चन्द्रमस्तं ब्रह्मभूर्भवा स्वरोमः गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वाराः परतराः अर्देन्दु धारेण रुद्वम् एतत्तव मनुस्वरूपम् हकारा पूर्वरूपं अकारो मध्यमरूपम् अनुस्वारशान्तरूपं बिन्दुरुत्तररूपं नादासन्दानं सहितासन्धिशेषा गणेशविद्या गणकऋषिः विचुद्रायत्री छन्दः गणपती देवता गण् गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तीः प्रचोदयात् एकदन्तं चतुर्हस्तं परामं कुशधारिणं रदं च वरदं च हस्ते विर्भाणं मुकशध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासिसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविभूतं तृष्टि यादो प्रकृतेः पुरुषात् परम् एवं यो नित्यं स योगी योगिना वराः नमो रातपतये नमो गणपतये नमो प्रथमपतये नमस्ते स्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओ शांती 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 आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल आयकॉन प्रेस करा धन्यवाद